द्वितीयः पाठः कः, का, किम, who, what. Introduction. To learn any language means to make sentences. Start with small sentences. Use new words and make sentences. We are going to learn to make such sentences in this lesson. एषः सः. एषः असीमः. He is Asim. एषः चलति. Glossary. चलति, walks. He walks. कः चलति? Who is walking? एषः असीमः चलति. Asim is walking. सः प्रसादः. He is Prasad. सः धावति. He is running. कः धावति? Who is running? सः प्रसादः धावति. Prasad is running. योगेशः धावति. Yogesh runs. अर्जुनः गच्छति. गच्छति, goes. Arjun goes. मेघः वर्षति. वर्षति, rains. Cloud rains. सिंहः गर्जति. गर्जति, roars. Lion roars. कृति छात्राः मञ्जूषाद्वयस्य सहायेन वाक्यानि वदन्ति. Students, using the words in bracket, make sentences and read it. उदाहरणम् छात्रः पठति. गिरीशः गायति. सिंहः पिबति. मयूरः नृत्यति. काकः पश्यति. काकः crow. पश्यति sees. गजः खादति. मूषकः गच्छति. शुनकः खेलति. शुकः वदति. शुकः parrot. शिक्षकः लिखति. बालकः नमति. अश्वः आगच्छति. अश्वः horse. मर्कटः उत्तिष्ठति. मर्कटः monkey. You can take or use गजः, मूषकः, शुनकः, शुकः, मर्कटः as subject instead of ashwa and make the sentences. भाषा अभ्यासः. चित्रं दृष्ट्वा वाक्यं लिखत. See the pictures and write the sentences. बालकः लिखति. Student writes. This student writes. मूषकः खादति. This is mouse. Mouse eats. गजः गच्छति. गजः elephant. Elephant walks. मर्कटः उत्पतति. This is monkey. Monkey jumps. एषा सा. एषा नीलिमा. This is नीलिमा. एषा गायति. She sings. का गायति? Who sings? एषा नीलिमा गायति. This Nilima sings. सा स्वाति. She is Swati. सा नृत्यति. She dances. का नृत्यति? Who dances? सा स्वाति नृत्यति. That Swati dances. कृतिः छात्रः स्वसमीपे दूरे उपविष्टस्य मित्रस्य विषये वाक्यं वदति. We can use एषः, एषा for the persons nearby and use सः, सा for the person far away and make the sentences. For example, यथा एषः सुभाषः उपविशति. सः संकेतः हसति. एषा नीता लिखति. सा सुवर्णा चलति. भाषा अभ्यासः. एकम् मञ्जूषायाः सहायेन वाक्यानि रचयत. Using words given in bracket, make sentences. उदाहरणम् हरिणः पश्यति. गायकः गायति. नृपः उपविशति. सः कथयति.
एषः क्षिपति। कः तिष्ठति? चटका पिबन्ति। विद्यार्थिनी वदति। नदी वहति। सा पश्यति। एषा आगच्छति। का हसति? द्वे चित्रं दृष्ट्वा वाक्यं लिखत। Seeing the picture, write sentences. बालिका हसति. The girl laughs. महिला गच्छति. This woman goes. शिक्षिका वदति. Teacher talks. पिपीलिका खादति. Ant eats. एतत् तत्. This or that. एतत् फलम्. This is fruit. एतत् पतति. This falls. किं पतति? What falls? एतत् फलं पतति. This fruit falls. तत् कमलम्. This is lotus. तत् विकसति. That blossoms. किं विकसति? What blossoms? तत् कमलं विकसति. That lotus blossoms. कृतिः. क्रियापदं योजयित्वा छात्राः वाक्यानि वदन्ति. Using verbs, students say sentences. व्यजनं भ्रमति. अपत्यं हसति. जलं वहति. रेलयानम् आगच्छति. क्रीडा. शिक्षकः एकैकं शब्दं वदति. शब्दस्य लिङ्गं ज्ञात्वा छात्राः क्रियां कुर्वन्ति. यथा यदि पुल्लिङ्गशब्दः तर्हि छात्राः हस्तम् उपरि कुर्वन्ति. यदि स्त्रीलिङ्गशब्दः तर्हि तालिकावादनम्. यदि नपुंसकलिङ्गशब्दः तर्हि ओम् इति ध्वनिः. Activity. Teacher will say one word. By seeing its gender, if the word is masculine, raise your hand. If it is feminine, clap. And if it is neuter, then say Om. शब्दाः. अश्वः. वृद्धा. पर्णं. वृक्षः. एषः. पेटिका. गगनं. हस्तः. सा. चषकः. कूपी. तत्. वनं. पात्रं. नदी. एषा. स्थालिका. फलं. यानं. पुरुषः. एतत्. उदरम्. भाषाभ्यासः. प्रथमः प्रश्नः. योग्यस्तम्भेषु शब्दान् लिखत. Write appropriate word. शब्दाः. चन्द्रः. लता. पत्रं. दुग्धं. पादरक्षा. अश्वः. विमानं. शाटिका. वृद्धः. पेटिका. गृहम्. उत्तराणि. सः. चन्द्रः. सः. अश्वः. सः. वृद्धः. सा. लता. सा पादरक्षा. सा शाटिका. सा पेटिका. तत् पत्रम्. तत् दुग्धम्. तत् विमानं. तत् गृहम्. द्वितीयः प्रश्नः. प्रश्ननिर्माणं कुरुत. यथा मृगाः धावति. कः धावति? Make question from following sentences. एकम्. छात्रः लिखति. कः लिखति? द्वे. फलं पतति. किं पतति? त्रीणि. बालिका गायति. का गायति? चत्वारि. मर्कटः खादति. कः खादति? पञ्च. एषा पश्यति.
का पश्यति? तृतीयः प्रश्नः। तालिकातः शब्दान् चित्वा कथां पूरयत। Complete the following story using the given words. तालिका भवति, पश्यति, क्षिपति, खिन्नः, काकः, पिबति, आगच्छति, भ्रमति। कथा। एकः काकः अतीव तृषार्तः। सः अत्र तत्र भ्रमति, किन्तु जलं नास्ति। सः वने एकं घटं पश्यति, किन्तु घटे जलम् अल्पम्। सः खिन्नः भवति। सः घटस्य समीपे पाषाणखण्डान् पश्यति। सः एकैकं पाषाणखण्डं घटे क्षिपति। तेन जलम् उपरि आगच्छति। काकः जलं पिबति, सन्तुष्टः च भवति। पठत, बोधत। अत्र हियर, तत्र देयर, कुत्र वेयर। शुनकः अत्र, डॉग इज हियर। बालिका अत्र, द गर्ल इज हियर। कन्दुकः कुत्र, वेयर इज बॉल। कन्दुकः अत्र, बॉल इज हियर। पर्वतः तत्र, माउंटेन इज देयर। वृक्षः तत्र, ट्री इज देयर। नदी कुत्र, वेयर इज रिवर। नदी तत्र, रिवर इज देयर। वायुः कुत्र, वेयर इज विंड। वायुः सर्वत्र, विंड इज एवरीवेयर। प्रकाशः कुत्र, वेयर इज लाइट। प्रकाशः सर्वत्र, लाइट इज एवरीवेयर। यानं कुत्र, वेयर इज वेहिकल। यानं अत्र नास्ति, वेहिकल इज नॉट हियर। यानं तत्र नास्ति, वेहिकल इज नॉट देयर। यानं अन्यत्र, वेहिकल इज एल्सवेयर। बालिका, कन्दुकः, शुनकः च एकत्र। गर्ल, बॉल and dog are together. गृहं, वृक्षः च एकत्र। House and tree are together. वदत, अत्र, तत्र, कुत्र, अन्यत्र, सर्वत्र, एकत्र।